ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಮಂಗಳವಾರ ದುರ್ಗಾದೇವಿ ಹಾಗೂ ಅವರ ಪುತ್ರರಾದ ಸ್ಕಂದ ಅಥವಾ ಸುಬ್ರಹ್ಮಣ್ಯ ದೇವರನ್ನು ಆರಾಧಿಸುವ ದಿನ. ಸುಬ್ರಹ್ಮಣ್ಯ ದೇವರನ್ನು ಗುಹಾ ಎಂದು ಕೂಡ ಕರೆಯುತ್ತಾರೆ. ಗುಹಾ ಪದದ ಅರ್ಥ ಪರಿಶ್ರಮ ಪಡುವುದು ಮತ್ತು ಕಾಳಜಿ ವಹಿಸುವುದು ಎಂದು. ಸುಬ್ರಹ್ಮಣ್ಯ ದೇವರು ಅತ್ಯಂತ ಪರಿಶ್ರಮಿ ಹಾಗೂ ಅವರು ತಮ್ಮ ಭಕ್ತರ ಕಾಳಜಿ ಅವರ ಮಕ್ಕಳಂತೆಯೇ ಮಾಡುತ್ತಾರೆ. ಹಾಗಾಗಿ ಅವರಿಗೆ ಗುಹಾ ಅನ್ನುವ ಹೆಸರು ಬಂದಿದೆ. ಈ ವಿಡಿಯೋದಲ್ಲಿ ನಾವು ಸುಬ್ರಹ್ಮಣ್ಯ ದೇವರ ಒಂದು ಅಪರೂಪದ ಮಂತ್ರವನ್ನು ಕೇಳೋಣ. ಈ ಮಂತ್ರದ ಹೆಸರು ಶ್ರೀ ಸುಬ್ರಹ್ಮಣ್ಯ ಭುಜಂಗ ಪ್ರಯಾತ ಮಂತ್ರ. ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಕೇಳಿದರೆ ಕಷ್ಟಗಳು ಪರಿಹಾರವಾಗುತ್ತವೆ. ಭುಜಂಗ ದೋಷ, ಅಂದರೆ ನಾಗದೋಷ ಪರಿಹಾರವಾಗುತ್ತದೆ, ಮಹಾಪಾಪ ನಾಶವಾಗುತ್ತದೆ ಹಾಗೂ ಯಾರು ಈ ಮಂತ್ರವನ್ನು ಪ್ರತಿದಿನ ಕೇಳುತ್ತಾರೋ ಅವರಿಗೆ ಮನೋವಾಂಛಿತ ಫಲ, ಅಂದರೆ ಅವರ ಎಲ್ಲಾ ಮನದಾಸೆಗಳು ನಿಶ್ಚಿತವಾಗಿ ಅತಿ ಶೀಘ್ರದಲ್ಲಿ ಈಡೇರುತ್ತವೆ. ಮಂತ್ರ ಕೇಳುವ ಮೊದಲು ಈ ಮಂತ್ರದ ಹೆಸರು ಶ್ರೀ ಸುಬ್ರಹ್ಮಣ್ಯ ಭುಜಂಗ ಪ್ರಯಾತ ಮಂತ್ರ ಯಾಕೆ ಎಂದು ತಿಳಿದುಕೊಳ್ಳೋಣ. ಈ ಮಂತ್ರದಲ್ಲಿ ಹಾವಿನ ಚಲನೆಯ ರೀತಿಯೇ ಶಬ್ದಗಳ ಏರಿಳಿತಗಳು ಇವೆ. ಹಾಗಾಗಿ ಈ ಮಂತ್ರದ ಛಂದಸ್ಸು ಭುಜಂಗ ಪ್ರಯಾತ ಮತ್ತು ಮಂತ್ರದ ಹೆಸರು ಶ್ರೀ ಸುಬ್ರಹ್ಮಣ್ಯ ಭುಜಂಗ ಪ್ರಯಾತ ಮಂತ್ರ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಮಾರ್ಕಂಡೇಯ ಮುನಿಗಳು ಯಾವ ಮಂತ್ರದ ರಚನೆ ಮಾಡಿದರು ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಬಿ, ಮಹಾಮೃತ್ಯುಂಜಯ ಮಂತ್ರ. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಮನೋಜ ನಿವೇಕರ್. ಮನೋಜ್ ಅವರೇ, ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿ 108 ಬಾರಿ ಕೇಳಿ ಎಂದು ಹೇಳುತ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡೋಣ. ಇವರಲ್ಲಿ ಯಾರು ನಾಗದೇವರಲ್ಲ? ಎ ಅನಂತಶೇಷ ದೇವರು, ಬಿ ವಾಸುಕಿ ದೇವರು, ಸಿ ಕಾಳಿಯ ದೇವರು, ಡಿ ಗರುಡ ದೇವರು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳುತ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಅತ್ಯಂತ ಶಕ್ತಿಶಾಲಿ ಶ್ರೀ ಸುಬ್ರಹ್ಮಣ್ಯ ಭುಜಂಗ ಪ್ರಯಾತ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳೋಣ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಸುಬ್ರಹ್ಮಣ್ಯಾಯ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನೋ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम् जना ये पठन्ते सदा ते महान्तो मनोवाञ्छित सर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम् जना ये पठन्ते सदा ते महान्तो मनोवाञ्छित सर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम् जना ये पठन्ते सदा ते महान्तो मनोवाञ्छित सर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम् जना ये पठन्ते सदा ते महान्तो मनोवाञ्छित सर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम् जना ये पठन्ते सदा ते महान्तो मनोवाञ्छित सर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम् जना ये पठन्ते सदा ते महान्तो मनोवाञ्छित सर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम् जना ये पठन्ते सदा ते महान्तो मनोवाञ्छित सर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम् जना ये पठन्ते सदा ते महान्तो मनोवाञ्छित सर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम् जना ये पठन्ते सदा ते महान्तो मनोवाञ्छित सर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छित सर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छित सर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छित सर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छित सर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छित सर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छित सर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छित सर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छित सर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छित सर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छित सर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छित सर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छित सर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छित सर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छित सर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छित सर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छित सर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छित सर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छित सर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छित सर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छितसर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छित सर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छित सर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छित सर्वकामान् लभन्ते। गुहस्तोत्रमेतत् कृतान्तारिसूनोः भुजङ्गप्रयातेन पद्येन कान्तम्। जना ये पठन्ते सदा ते महान्तो मनोवाञ्छित सर्वकामान् लभन्ते।